श्रीदेव गुरुवन्दनम् यो भक्तविघ्नौघविनाशशीलः संसिद्धिसम्पादनभूरिलीला श्रेयो निमित्तं विनयेन नित्यम् तं भावये योगिजनैः समिद्धम्। यो देवदेव शमिलोकसेव्यः जागर्ति संसारहिते सदैव तं योगगम्यं भुवनैकनम्यं नमामि भक्त्या भवतां भञ्जन्। शक्त्या सनाथं यतिलोकनाथं गंगाधरं भावितयोगपाथं सिद्धेश्वरं लोकहितैषिवर्यं नमामि भक्त्या साधुचर्यम्। नारायणं योगकलाप्रदानं शान्तस्वभावं कलितात्मवानं भक्तप्रियं दिव्यगुणावतारं वन्दे गुरुं तं परमार्थसारम्। ओ योगदीक्षा कलनः प्रवीणः सच्छास्त्रसिद्धान्तविदां धुरिणः तं योगमानन्दमथो दधानं गुरुं भजेऽहं बहु सावधानं। यो मुक्तिकामान् प्रतिभूरिरागः सांसारिकव्याप्रतिहीनराग